नमस्य श्री पंचमुख हनुमत मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्रों कीलकां क्रों कवचां क्लीं अस्त्राय फटेति दिग्बन्धः। श्रीगुरुर्वाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिकन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेण विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मोष्णीं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्यो गन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटेशं महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति वामलता। ॐ हरिमरकटाय स्वाहा
ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ अस्य श्री पञ्चमुखहनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्रों कीलकां क्रों कवचां क्लीं अस्त्राय फटेति दिग्बन्धः। श्रीगुरुर्वाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं कारुरं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिग्रन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेण बिभ्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्यो गन्धानुलेपनां सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखां पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटे सम्महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नशयति नशयति शत्रुकुलं
यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुख विराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्वौं कीलकां क्वौं कवचां क्वैं अस्त्वाय फटेति दिग्बन्धः। श्रीगुरुवाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिग्वन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेम विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मोष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्यो गन्धानुलेपनां सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखां पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटे सम्महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर
हविमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ अस्य श्री पञ्चमुखहनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्रों कीलकां क्रों कवचां क्लीं अस्त्राय फटेति दिग्बन्धः। श्रीगुरुर्वाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिग्रन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेण विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्यो गन्धानुलेपनां सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखां पञ्चाशमच्युतानेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटे सम्महोत्साहं
सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ अस्य श्री पञ्चमुख हनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुख विराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्वौं कीलकां क्वौं कवचां क्वैं अस्त्वाय फटेति दिग्बन्धः श्रीगुरुवाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागपशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिग्वन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेम विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मोष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्य गन्धानुलेपनां सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखां पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे
रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटेशं महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमरकटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ अस्य श्री पञ्चमुखहनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्वौं कीलकां क्वौं कवचां क्वैं अस्त्वाय फटेति दिग्बन्धः श्रीगुरुवाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिकन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेम विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मोष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनां सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखां
पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटे सम्महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमरकटमरकटमन्त्रमिदं लिख्यति वामतले यदि नशयति शत्रुकुलं यदि मुञ्चति वामलता ॐ हरिमरकटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा अस्य श्री पञ्चमुखहनुमतमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजां श्रीं शक्तिः क्रों कीलकां क्रों कवचां क्लीं अस्त्राय फटेति दिग्बन्धः श्रीगुरुवाच अथ ध्यानं प्रवक्ष्यामि सर्वाङ्गसुन्दरी यत् कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं द्विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभां द्रष्टाकरालवदनं भ्रुकुटिकुटिलेक्षराम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं कारुभं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनाम् उत्तरं शोकरं वक्त्रं कृष्णं दीप्तं नभोपमां पातालसिंहवेतालो ज्वररोगादिग्रन्तनाम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परां येन वक्त्रेम विप्रेन्दो तारकाख्यं महासुरां जङ्घानशरं तस्यात् सर्वशत्रुहरं परां ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं अङ्कुशपर्वतां मोष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलो भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवाम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् श्वेतासनोपविष्टं तं सर्वाभरणभूषितां
दिव्यमाल्याम्बरधरं दिव्यो गन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युत अनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरकपिराजवर्यं पीताम्बरादिमुकुटे रूपशोभिताङ्गां पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मरकटेशं महोत्साहं सर्वशत्रुहरं परां शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति वामलता ॐ हरिमरकटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा।